रञ्च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गः प्रवर्तमानः अस्ति। अस्मिन् वर्गे एतदस्ति 34तमं सत्रम्। पूर्वतने सत्रे वयं बध्नाति इति क्रियापदस्य प्रयोगे वाक्यानि कथं प्रयोक्तव्यानि इति चिन्तयन्तः आस्म। शुद्धिकौमुदी पुस्तके पृष्ठसंख्या 22+1तमं पृष्ठम्। 22+1तमं पृष्ठम्। तत्र अन्तिमं वाक्यम् अस्ति, बालः स्तम्भे रज्जुं बध्नाति। बालः स्तम्भे रज्जुं बध्नाति। अयमपि प्रयोगः साधुः। यद्यपि अत्र बन्धधातोः एव प्रयोगः अस्ति, रज्जोः उपयोगः अपि अस्ति, तथापि रज्ज्वाः न तृतीया। पूर्वतनवाक्यं स्मरामः। आरक्षकाः चोरस्य हस्ते निगडं बद्धवन्तः इति वाक्यम् अशुद्धम्। चोरस्य हस्तं निगडेन बद्धवन्तः इति वक्तव्यम् इति निर्णयं श्रावितवन्तः। तथा चेत् अत्रापि बालः स्तम्भं रज्ज्वा बध्नाति एवं किमपि तृतीयाविभक्तेः प्रयोगः करणीयः आसीत् किम् इति शङ्का भवति। तस्याः शङ्कायाः समाधानं वदति ग्रन्थकारः। यद्यपि अत्र बन्धधातोः एव प्रयोगः, रज्जोः उपयोगः अपि अस्ति, तथापि रज्ज्वाः न तृतीया। तत्र कारणं तु रज्जोः अर्थः, धातोः अर्थः। कारणं तु धातोः अर्थः। अत्र बन्धनं नाम एकदेशे योजनं। तस्यां क्रियायां रज्जोः एव कर्मत्वम्। धातोः अर्थः अस्ति कः? बन्धनं नाम एकदेशे योजनम्। एकदेशे नाम कस्मिंश्चित् एकस्मिन् भागे योजनं, रज्जोः योजनं। तस्यां क्रियायां रज्जोः एव कर्मत्वं, साधनत्वं न। साधनत्वं चेत् तृतीयाविभक्तेः भवेत्, किन्तु अत्र एकदेशे योजनम् इति रूपायां क्रियायां रज्जोः एव कर्मत्वं। तस्मात् कारणात् तस्याः द्वितीयाविभक्तिः अस्ति, युज्यते। एवं बन्धधातोः प्रयोगाः विविधेषु अर्थेषु सम्भवन्ति। अतः अर्थं विविच्य कस्य पदस्य कर्मत्वं, कस्य पदस्य साधनत्वम् इत्यादयः अंशाः निर्णेतव्याः। कर्मत्वं निर्णीतम् अस्ति चेत् द्वितीयाविभक्तिः, साधनत्वं निर्णीतम् अस्ति चेत् तृतीयाविभक्तिः इति निर्णयः। अग्रिमं वाक्यं 23+1तमं पृष्ठम्। राजा हस्ते खड्गं गृहीतवान्। एतादृशानि बहूनि वाक्यानि वयमपि वदामः।
सः पुस्तकं हस्ते गृहीतवान् तादृशं वाक्यं राजा हस्ते खड्गं गृहीतवान् हस्ते इति सप्तमी अस्थाने हस्तेन इति प्रयोक्तव्य का विभक्तिः प्रयोक्तव्या तृतीया विभक्तिः प्रयोक्तव्या हस्तेन इति अत्र गृहीतवान् इत्यत्र ग्रहणक्रिया उच्यते ग्रहणकर्मीभूतः अस्ति खड्गः अतः तस्मात् द्वितीया ग्रहणक्रियायां हस्तः भवति साधनं तदेव करणं तस्मात् तृतीया भवेत् कर्तृकरणयोः तृतीया इति सूत्रेण कर्तृकरणयोः तृतीया इति सूत्रेण करणवाचकस्य अधिकरणत्वं न सिद्ध्यति तस्मात् सप्तमी विभक्तिः अस्थाने अतः किं वक्तव्यं राजा हस्तेन खड्गं गृहीतवान् शिक्षकः हस्तेन पुस्तकं गृहीतवान् इदानीम् अस्मिन् वाक्ये राजा हस्तेन खड्गं गृहीतवान् इति वाक्ये ग्रहणानन्तरं खड्गः हस्ते तिष्ठति इति तु सत्यम् अहं हस्ते इति सप्तमी विभक्तिमेव वक्तुम् इच्छामि किमर्थम् इति चेत् खड्गः हस्ते तिष्ठति खलु इति प्रश्नः भवेत् तस्य उत्तरं वदन् अस्ति ग्रन्थकारः ग्रहणानन्तरं खड्गः हस्ते तिष्ठति इति तु सत्यम् अतः खड्गस्य हस्ते स्थितिः यदा उच्यते तदा सप्तमी सूपपन्ना स्यात् तदनन्तरं सः हस्तेन खड्गं गृहीतवान् अस्ति हस्ते खड्गः अस्ति तदा प्रयोगः क्रियते चेत् सप्तमी विभक्तिः उपपन्ना भवति युज्यते एव प्रकृतवाक्ये तु ग्रहणक्रिया कथनविषयः ग्रहणं यदस्ति तदेव वक्तुम् इच्छन्नस्ति वाक्यस्य प्रयोक्ता तदवसरे हस्तस्य करणत्वम् एव तस्मात् तृतीया एव युक्ता न तु सप्तमी अतः राजा हस्तेन खड्गं गृहीतवान् शिक्षकः हस्तेन पुस्तकं गृहीतवान् छात्रः हस्तेन लेखनीं गृहीतवान् एतादृशाः प्रयोगाः उचिताः भवन्ति अग्रिमं वाक्यम् अनुजः तथा पित्रा सह गतवान् सः तच्छब्देन यः कोऽपि उच्यते गोविन्दः इति चिन्त्यताम् गोविन्दः कुत्रापि गतवान् तेन सह अनुजः अपि गतवान् अनुजमपि पितरमपि सः नीतवान् वाक्यप्रयोगः अस्ति सः अनुजः तथा पित्रा सह गतवान् एवं न वक्तव्यम् अनुजेन पित्रा च सह गतवान् इति वक्तव्यम् सः प्रधानकर्ता अप्रधानकर्ता पिता अतः तस्मात् तृतीया विभक्तिः सह युक्ते अप्रधाने इति सूत्रेण अनुजः अपि अप्रधानकर्ता गतवान् इति गमनक्रियायां पिता इत्यपि कर्ता तथैव पुत्रः अनुजः अपि कर्ता किन्तु तौ द्वौ अपि अप्रधानकर्तारौ सः यः अस्ति सः प्रधानकर्ता अस्ति अतः
तस्मादपि तृतीया स्यादेव, अनुज शब्दादपि तृतीया स्यादेव। उभयोः समुच्चय बोधनाय चकार प्रयोगः एव वरम्। किमर्थं विशेषतया एतद् वाक्यम् उदाहृतम् अस्ति इति चेत् भिन्न भिन्न राज्येषु मातृभाषा प्रभाव कारणतः एतादृशानि वाक्यानि उच्यन्ते। सः अनुजः तथा पित्रा च सः गतवान्, एतादृशानि वाक्यानि श्रुतिपथम् आगच्छन्ति। तदर्थम् उक्तमस्ति एवं न वक्तव्यम्, अनुजेन पित्रा च सः गतवान् इति वक्तव्यम्। अग्रिमं वाक्यं परिशीलयामः। अत्र अव्यवस्थायाः लेशमात्रम् अपि अवकाशः नास्ति। अस्माकं सर्वा सुव्यवस्था अस्ति। अस्माकं व्यवस्थायां कापि अव्यवस्था भवितुमेव नार्हति। अव्यवस्थायाः लेशमात्रम् अपि अवसरः नास्ति इति वाक्यप्रयोगः अस्ति। लेशमात्रेण इति प्रयोक्तव्यम्। किमर्थम् इति चेत् इदानीं चिन्तनं क्रियते। लेशमात्रम् इति प्रथमान्तं पदम्, अवकाशः अपि प्रथमान्तं, लेशमात्रम् अपि अवकाशः। लेशमात्रम् इति नपुंसकलिङ्गे, अवकाशः इति पुल्लिङ्गे, किन्तु उभयत्रापि प्रथमा विभक्तिः एव। तयोः विशेषणविशेष्यभावः वक्तव्यः भवेत्, किन्तु स च तयोः न घटते। तयोः शब्दयोः विशेषणविशेष्यभावः न घटते। तन्नाम लेशमात्रम् इत्यस्य नास्ति इत्यत्र अन्वयः। लेशमात्रम् अनन्तरम् अग्रे तु नास्ति इत्यस्ति, अवकाशः नास्ति। लेशमात्रम् इत्यस्य नास्ति इत्यत्र अन्वयः। तन्नाम लेशमात्रम् इत्यस्य नास्ति इत्यत्र अन्वयः। अतः लेशमात्रपदात् तृतीया स्यात्। अतः लेशमात्रेण अपि अवकाशः नास्ति इति वाक्यस्य आनुपूर्वी भवेत्। लेशमात्रं न, लेशमात्रेण अपि अव्यवस्थायाः अवकाशः नास्ति इति वाक्यस्य आनुपूर्वी एवमस्ति चेत् उत्तमम्। अग्रिमं पृष्ठम् 24,100 पृष्ठम्। प्रथमं वाक्यमस्ति पुरुषाणां कृते अत्र प्रवेशः निषिद्धः। महिलानामेव काचित् सभा प्रवर्तमाना अस्ति। तत्र फलकं लिखितम् अस्ति, अथवा कश्चन वदति पुरुषाणां कृते अत्र प्रवेशः निषिद्धः। एतस्मिन् वाक्ये कृते इति पदं परिहरणीयम्। तस्य पदस्य आवश्यकता एव नास्ति। अतः कृते इति पदस्य परिहारः करणीयः। किमर्थम् इति चेत् पुरुषाणां कृते अत्र प्रवेशः निषिद्धः इत्यस्मिन् वाक्ये निषिद्धः तु प्रवेशः। सः केषाम् इति जिज्ञासायां पुरुषाणाम् इति उत्तरम्। प्रवेशः निषिद्धः। केषां प्रवेशः निषिद्धः? पुरुषाणां प्रवेशः निषिद्धः इति उत्तरम्। उत्तरं षष्ठ्यन्तेन पुरुषाणाम् इति उत्तरं षष्ठ्यन्तेन। एवं षष्ठ्यन्तस्य पुरुषाणाम् इत्यस्य
प्रवेशः इत्यत्र अन्वयः। तयोः मध्ये कृते इत्यस्य निवेशनस्य न कापि आवश्यकता। अनन्तरं कृते इत्यस्य निमित्तार्थकता, निमित्तार्थस्य न कापि प्रसक्तिः अत्र, अतः तस्य परिहारः एव युज्यते। वृथा कृते इत्यस्य प्रयोगः अत्र नावश्यकः। पुरुषाणां प्रवेशः निषिद्धः इति कथनेनैव इष्टसिद्धिः। पुरुषाणां प्रवेशः निषिद्धः इत्येषा कृतेरहिता आनुपूर्वी एव अपेक्षितम् अर्थं गमयितुं समर्था अस्ति। अतः वयं तथा एव प्रयुञ्ज्महे। अत्र पुरुषाणां प्रवेशः निषिद्धः। एवम् अग्रिमं वाक्यमस्ति, सः सुमहत् उपकारं कृतवान्। कश्चन अन्यस्य कस्यचित् उपकारं करोति, तदा सः वदन्नस्ति सः महत् केवलं न सुमहत् उपकारं कृतवान्। महत् इति रूपम् अत्र असाधु। किमर्थम् इति चेत् महत् शब्दः पुल्लिङ्गे महान्, महान्तौ, महान्तः इति रूपाणि भवन्ति। सु इति उपसर्गस्य योजनं, सुमहान्, सुमहान्तौ, सुमहान्तः। द्वितीया विभक्ति एकवचनरूपं भवति सुमहान्तम्। अतः सुमहान्तम् उपकारं कृतवान् इति वक्तव्यम्। किमर्थम् इति चेत् उपकारः पुंसि, तद्विशेषणं महच्छब्दः अपि पुंसि एव स्यात्। सुमहच्छब्दः अपि पुंसि एव स्यात्। उपकारशब्दस्य द्वितीयान्तत्वात् सुमहच्छब्दः अपि द्वितीयान्ततया एव प्रयोक्तव्यः। तदा सुमहान्तम् इति रूपम्। उपकारशब्दः नपुंसके इति मत्वा भ्रान्त्या नपुंसकलिङ्गविशिष्टं विशेषणं प्रयुक्तं स्यात् अत्र। इत्युक्ते यदि विशेष्यरूपेण नपुंसकलिङ्गशब्दस्य प्रयोगः कृतः स्यात्, यथा सः सुमहत् कार्यं कृतवान्। कार्यम् इति नपुंसकलिङ्गशब्दः अस्ति। यदि तस्य शब्दस्य प्रयोगः कृतः स्यात् तर्हि सः सुमहत् कार्यं कृतवान् इति वाक्यं शुद्धं भवितुम् अर्हति। अत्र तु विशेष्यत्वेन उपकारः इति पुल्लिङ्गशब्दः प्रयुक्तः अस्ति। तस्मात् कारणात् एवं प्रयोगः न युज्यते इति उक्तम् अस्ति। अग्रिमं वाक्यं परिशीलयामः। अत्रापि महच्छब्दस्य विषये एव अस्ति। एषः महान् सन्तोषस्य विषयः। महतः इति प्रयोक्तव्यम्। एषः महतः सन्तोषस्य विषयः इति वाक्यप्रयोगः भवेत्। सन्तोषः अत्र षष्ट्यन्तत्वेन प्रयुक्तः। तद्विशेषणं महच्छब्दः अपि षष्ठ्यन्तः एव स्यात् खलु। सन्तोषस्य इति षष्ठी प्रयोगः, अतः माच्छब्दस्यापि प्रयोगः षष्ठ्यन्तस्य एव भवेत् खलु। अतः महतः इति प्रयोगः साधुः। प्रथमानन्तरं प्रथमान्तस्य महानित्यस्य
विषये अन्वयः वक्तुं शक्यः, केचन अन्यप्रकारेण व्याख्यानं कुर्युः। एषः महान् सन्तोषस्य विषयः, तत्र विशेष्य विशेषणभावः महान् शब्दस्य सन्तोषशब्दस्य च नास्ति, किन्तु महान् इत्यस्य विषयः इत्यस्य, तदा उभयत्रापि प्रथमविभक्तिः एव अस्ति, युज्यते इति केचन वदेयुः। महान् इत्यस्य विषयः इत्यत्र अन्वयः वक्तुं शक्यः, तदा महान् विषयः इति वाक्यविन्यासः भवेत्। तदा तु वस्तुतः एषः सन्तोषस्य महान् विषयः, तथा वाक्यविन्यासः भवेत्। किन्तु वक्तुः आशयः तु महत्त्वं सन्तोषे भवेत् इति, न विषये। कश्चन विषयः अस्ति, तस्मिन् विषये तस्य महान् सन्तोषः, सन्तोषे महत्त्वं सः वक्तुम् इच्छति, अतः महतः सन्तोषस्य विषयः इति। सन्तोषस्य आधिक्यं प्रतिपादयितुम् इच्छति सः, तस्मात् सन्तोषे एव तस्य अन्वयः भवेत्, ततः षष्ठ्यन्तता एव साधु। अतः महतः सन्तोषस्य विषयः एवं प्रयोगः करणीयः। अग्रिमं वाक्यम् अस्ति। कश्चन कार्यकर्ता अस्ति, तस्य नाम भूषणः। सः भ्रातृतुल्यः, अतः भूषणं भ्रातरं मन्यमानः तं भूषणभ्राता इति शब्देन निर्दिशति। इदानीम् आह्वानं कृत्वा वदन्नस्ति, भूषणभ्राता अत्र आगच्छ, भूषणभ्राता अत्र आगच्छ। एतदपि वाक्यं बहुत्र श्रूयते। भ्रातृशब्दं योजयित्वा भूषणभ्राता आगच्छतु, महेशभ्राता उपविशतु इत्यादि वाक्यानि श्रूयन्ते। भूषणभ्राता इति संबोधनम् अयुक्तं, भूषणभ्राता इति संबोधनम् अयुक्तं। भूषणभ्रातः इति संबोधनीयं, नाम अन्ते विसर्गः भवेत्, भूषणभ्रातः। भूषणः इति भ्राता भूषणभ्राता, विग्रहवाक्यं भूषणः इति भ्राता भूषणभ्राता। तस्य सम्बुध्यन्तं रूपं भूषणभ्रातः इति। ऋकारान्तस्य शब्दस्य संबोधने विसर्गस्य श्रवणं, भ्रातृशब्दः चेत् भ्रातः इति संबोधनं, मातृशब्दः अस्ति चेत् मातः इति संबोधनं। नमस्ते नमस्ते जगदेकमातः इति संबोधनम् अस्ति। पितः इति पितृशब्दस्य पितः इति संबोधनम्। एतादृशानि उदाहरणानि सन्ति। तस्मात् कारणात् भूषणभ्रातः इति संबोधनं करणीयम्। वस्तुतः तु भ्रातः भूषण इति व्यस्तः प्रयोगः एव शोभते। हे भ्रातः भूषण अत्र आगच्छ, एतादृशः प्रयोगः एव शोभते। नैव अहं समस्तं पदमेव कर्तुम् इच्छामि इति यदि उच्यते उच्यताम्, किन्तु भूषणभ्रातः इति संबोधनं क्रियताम्। 25,100 पृष्ठं प्रथमं वाक्यमस्ति। अन्नदाता सुखी भव। बहूनाम् एषः सम्प्रदायः अस्ति। भोजनानन्तरम् अस्मभ्यं भोजनं यः दत्तवान्, अन्नं यः दत्तवान्, तस्य स्मरणं कर्तव्यम्।
कार्तज्ञं निवेदनीयं तदर्थम् आशीर्वादरूपेण वाक्यं वदामः। अन्नदाता सुखी भव इति वदामः बहवः। तस्य वाक्यस्य विषये चिन्तनं प्रवर्तते। अन्नदाता सुखी भव इति न वक्तव्यम्। अन्नदातः इति प्रयोगः वरम्। अन्नदातः सुखी भव इति प्रयोगः वरम्। किमर्थम् इति चेत् अन्नदातारम् उद्दिश्य उच्यमानं वचनम् एतत्। अतः अन्नदातृ शब्दस्य संबोधनमेव अत्र प्रयोक्तव्यम्। यः अन्नं भोजनं दत्तवान् अस्ति तम् उद्दिश्य एतद्वाक्यम् उच्यते। हे अन्नदातः त्वं सुखी भव इति। अन्नदातृ शब्दस्य संबोधनरूपम् अन्नदातः इति। यथा भूषणभ्रातृ शब्दस्य भूषणभ्रातः इति संबोधनरूपमासीत्, तथैव अन्नदातृ शब्दस्य संबोधनरूपं भवति अन्नदातः इति। विसर्गः तत्र श्रूयते। लौकिकाः नाम संस्कृतम् अजानानाः, संस्कृतं किंचित् जानन्तः अपि शब्दरूपाणि प्रक्रियां वा अजानानाः एतादृशान् प्रयोगान् कुर्वन्ति। परम्परया आगतं, मम पिता वदति स्म अतः अहमपि वदामि। भोजनसमाप्तिसमये अन्नदाता सुखी भव इति वक्तव्यम् इति तेन क्रमेण वयं केचन वदामः। किन्तु ग्रन्थकारः लिखति अन्नदातः सुखी भव इति वक्तव्यम्। यदि अन्नदाता सुखी भव इत्येतदपि समर्थनीयमेव इति तीव्रेच्छा अस्ति, न परम्परया आगतमस्ति, अहम् एतावन्ति वर्षाणि तथैव प्रयोगं कृतवान्, अतः अन्नदाता सुखी भव इत्यपि शुद्धमेव इति समर्थनीयम् इति तीव्रा इच्छा अस्ति चेत्, यदि तीव्रा इच्छा अस्ति तर्हि अन्नस्य दानकर्ता त्वं सुखी भव इति व्याख्यानेन सन्तुष्यता। अनिवार्यं चेत् एवमपि व्याख्यानं कर्तुं शक्यते। अन्नदाता त्वं नाम अन्नस्य दाता यः अस्ति सः त्वम् अन्नदाता प्रथमाविभक्तिः, अनन्तरं त्वाम् उद्दिश्य कथ्यते सुखी भव। एवमपि साधयितुं शक्यम्। शुद्धमेव इति साधनीयमेव इति तीव्रेच्छा अस्ति चेत् अन्नस्य दानकर्ता त्वं सुखी भव इति व्याख्यानं कृत्वा सन्तोष्टव्यम् इति व्याख्यानेन सन्तुष्यता इति ग्रन्थकारः वदति। तन्नाम ग्रन्थकारस्य पूर्णा अनुमतिः नास्ति तत्र। अन्नदातः सुखी भव इति प्रयोगः एव योग्यः प्रशस्तः इति सः मन्यते। अग्रिमं वाक्यं परिशीलयामः। शिवरामः स्नातककक्ष्यायाम् उत्तीर्णः। पदवीकक्षा इत्यर्थे स्नातककक्षा इति शब्दस्य प्रयोगः क्रियते। शिवरामः कश्चन छात्रः पठन् आसीत्, तस्य विषये उच्यते। शिवरामः स्नातककक्ष्यायाम् उत्तीर्णः। स्नातककक्ष्याम् इति प्रयोगः प्रशस्ततरः। सप्तमी विभक्तिः पूर्वं प्रयुक्ता आसीत्, तत्र द्वितीया विभक्तेः प्रयोगः वरम्। किमर्थम् इति चेत्
उत्तीर्णः इत्यत्र उत् उपसर्गपूर्वकात् तरणार्थकात् तृ धातोः कृतप्रत्ययः तृ प्लवनतरणयोः इति धातुः अस्ति उत् इति उपसर्गः तस्य क्तप्रत्ययान्तं रूपम् अस्ति उद् उपसर्गपूर्वकः तरतिः सकर्मकः उत् उपसर्गपूर्वकः भवति चेत् एषः तरति तृ धातुः सकर्मकः भवति तस्य कर्म भवति कक्ष्या उत्तीर्णः इत्यस्ति काम् उत्तीर्णः कक्ष्याम् उत्तीर्णः अतः कक्ष्यायाः द्वितीया एव स्यात् यदि सप्तमी प्रयुज्येत तर्हि कक्ष्यायाः अधिकरणता एव स्यात् तदानीं कर्मत्वम् अन्यस्य स्यात् वक्त्रा तु कक्ष्यायाः एव उत्तरणम् इष्यते स्नातककक्ष्याम् उत्तीर्णः तदेव इष्यते अतः कक्ष्यामिति द्वितीया एव साध्वी यदि कक्ष्यायाः अधिकरणता एव इष्यते तर्हि स्नातककक्ष्यायाम् उत्तीर्णता प्राप्ता अस्ति इति उच्यताम् अधिकरणत्वं सप्तमी एव यदि इष्यते स्नातककक्ष्यायाम् उत्तीर्णता प्राप्ता एवं वक्तुं शक्यते अथवा शिवरामः स्नातकपदवीं प्राप्तवान् अस्ति इति वा उच्यताम् प्रसंगवशात् अत्र कक्ष्या इति शब्दस्य उपरि एकं चिह्नं कृत्वा अधः पादटिप्पणी लिखिता अस्ति कक्ष्या इत्यर्थे कक्षा इति यकाररहितं रूपमपि साधु एव बहुत्र कक्षा इति शब्दस्य प्रयोगः क्रियते प्रथमकक्षायां पठति द्वितीयकक्षायां पठति सः प्रयोगः अपि उचितः एव तादृशरूपमपि अस्ति इति कोशप्रामाण्यमपि अत्र दर्शितम् अस्ति अतः कक्ष्या इति वा उच्यतां कक्षा इति वा उच्यताम् अग्रिमं वाक्यमस्ति बालकः चित्रे वर्णं लिम्पति बालकः चित्रे वर्णं लिम्पति वर्णम् इति द्वितीया अयुक्ता वर्णेन इति तृतीयान्तं प्रयोक्तव्यं तदा वाक्यं कथं भवति बालकः चित्रे चित्रं वर्णेन लिम्पति चित्रशब्दस्य द्वितीया विभक्तिः चित्रं वर्णेन लिम्पति एवं प्रयोगः करणीयः लिम्पतेः प्रयोगे कर्ता बालकः लेपनकार्यं कः करोति बालकः करोति अतः क्रियायां कर्ता तु अस्ति बालकः कर्म किमस्ति चित्रमेव कर्म कर्मणः द्वितीया अतः बालकः चित्रम् अनन्तरम् अतः बालकः चित्रं लिम्पति इति वाक्यम् लेपनक्रियायां वर्णस्य साधनत्वं नाम करणत्वं तस्य तस्मात् कारणात् तृतीया विभक्तिः अतः वर्णेन इति तृतीयान्तपदस्य प्रयोगः एव साधुः मातृभाषा प्रभावकारणतः वयं द्वितीया विभक्तिं कदाचित् वदेम किन्तु किं वक्तव्यं बालकः चित्रं वर्णेन लिम्पति इति प्रयोगः योग्यः अग्रिमं पृष्ठं 26,100तमं पृष्ठं प्रथमं वाक्यमस्ति महान् वृक्षः पर्वतशिखरात् अधः अपतत्
महान् पर्वतः अस्ति कश्चन, पर्वतस्य शिखरम् अस्ति, तस्मात् पर्वतशिखरात् कश्चन महान् वृक्षः अधः अपतत्, पर्वतशिखरात् अधः अपतत्। अत्र वस्तुतः पर्वतशिखरस्य अधः इति प्रयोगः साधुः। पर्वतशिखरस्य इति षष्ठी विभक्तेः प्रयोगः साधुः। किमर्थम् इति चेत् अधः इत्येतत् एकम् अव्ययम्, अधः उपरि यथा अव्ययमस्ति तथैव अधः इत्यपि एकम् अव्ययम्। अधः शब्दात् अस्तात्यर्थे असि प्रत्ययः अधादेशश्च। अधः इत्येतत् कथं सिद्धम् इत्यस्य विवरणं क्रियमाणमस्ति। अधस्य शब्दात् अस्तातिः इत्यर्थे असि प्रत्ययः अधादेश, अनन्तरं सिद्धमभवत् अधः इति रूपं सिद्धमभवत्। षष्ट्यतसर्थप्रत्ययेन इति सूत्रेण पञ्चम्याः अपवादत्वेन षष्ठी, पूर्वं पञ्चमी विभक्तिः उक्ता आसीत्, पंचमी विभक्तेः अपवादरूपेण षष्ठी विभक्तिः उच्यते अनेन सूत्रेण। अतः पर्वतशिखरस्य अधः इति प्रयोगः साधुः। तदा कश्चन अन्यथापि व्याख्यानं कर्तुं यतते चेत् ग्रन्थकारः वदति अत्र पतनम् उच्यते। अतः पतनं भवति चेत् किं भवति? वियोगः भवति। अतः वियोगे अवधिभूतात् पंचमी एव साधुः इति यदि उच्यते तर्हि पर्वतशिखरात् अपतत् इति प्रयुज्यताम्। पर्वतशिखरात् अपतत् इति प्रयुज्यताम्। अधः शब्दः निवार्यताम्। पर्वतः अस्ति, पर्वतस्य शिखरम् अस्ति, वृक्षः शिखरस्य उपरि अस्ति, ततः पतति चेत् अधः एव पतति। अधः शब्दस्य प्रयोगं विनापि सः अर्थः ज्ञायते एव। अतः अधः शब्दस्य परिहारः क्रियताम्। पर्वतशिखरात् पतति इति प्रयोगः क्रियताम्। अधः शब्दः यदि प्रयुज्यते तर्हि षष्ठी प्रयोक्तव्या एव। किमर्थमिति चेत् पंचम्याः अपवादरूपेण षष्ठी उक्ता अस्ति। अधः शब्दस्य प्रयोगः क्रियते तर्हि पर्वतशिखरस्य अधः इति वक्तव्यम्। सरलः उपायः नाम अधः शब्दस्य परिहारः। पर्वतशिखरात् पतति इति वदामः। अग्रिमं वाक्यं, भवतः आगमनात् पञ्चभ्यः दिनेभ्यः पूर्वं एषा घटना घटिता। भवतः आगमनात् पञ्चभ्यः दिनेभ्यः पूर्वं एषा घटना घटिता। अत्रापि आगमनस्य पञ्चभ्यः दिनेभ्यः पूर्वम् इति प्रयोक्तव्यम्। आगमनात् इति पंचमी न प्रयोक्तव्या, आगमनस्य इति षष्ठी विभक्तिः प्रयोक्तव्या। आगमन शब्दोत्तरं पंचमी अस्थाने। पूर्व शब्दस्य दिग्वाचकत्वात् अन्यारादित अर्थ इत्यादि सूत्रेण दिग्वाचक शब्दः अपि अस्ति चेदपि पंचमी विभक्तिः। यद्यपि दिशि दृष्टः शब्दः दिक्शब्दः, दिशि दृष्टः शब्दः दिक्शब्दः इति उक्तत्वात् कालवाचिनः अपि दिग्वाचकत्व व्यपदेशः। अत्र
पंचभ्यः दिनेभ्यः इति दिनशब्दः अस्ति। दिनशब्दः कालवाचकः शब्दः, किन्तु कालवाचकशब्दस्यापि सः अर्थः अस्ति इति कथ्यते। तस्मात् पंचभ्यः दिनेभ्यः इति पंचमी साध्वी। पूर्वशब्दस्य आगमनशब्देन योगः तु नास्ति अस्मिन् वाक्ये, अतः संबंधार्थे षष्ठी आगमनस्य इति प्रयोगः। यदि अत्र अस्मिन् वाक्ये आगमनात् पंचभ्यः दिनेभ्यः पूर्वम् इत्यस्मिन् वाक्ये पूर्वशब्दस्य योगः आगमनशब्देन इष्यते, पूर्वशब्दस्य योगः आगमनशब्देन यदि इष्यते तदा तु पंचभ्यः दिनेभ्यः इत्येतत् अनन्वितं तिष्ठेत्, अन्वयः एव न भवति। अतः आगमनशब्देन योगः नास्ति पूर्वशब्दस्य, अतः तस्मादपि पंचमी न युज्यते। अतः मथितार्थः कः इति चेत् आगमनस्य पंचभ्यः दिनेभ्यः पूर्वम् इति षष्ठी विभक्तेः प्रयोगः एव योग्यः। अग्रिमं वाक्यम्। विद्या प्राप्तजन्मनः मनुष्यस्य मोक्षमार्गम् उपदिशति। विद्यायाः प्रयोजनं किम् इति प्रश्नः। उत्तरम् उच्यते विद्या किं करोति इति चेत् मोक्षमार्गम् उपदिशति। कस्य इति प्रश्नः क्रियते चेत् प्राप्तजन्मनः मनुष्यस्य, यः मनुष्यः प्राप्तजन्मा अस्ति तस्य मनुष्यस्य, प्राप्तजन्मनः मनुष्यस्य मोक्षमार्गम् उपदिशति विद्या इति वाक्यम्। प्राप्तजन्मनः मनुष्यस्य इति षष्ठे अस्थाने प्राप्तजन्मानं मनुष्यम् इति द्वितीयान्तं प्रयोक्तव्यम्। तदा वाक्यस्य आनुपूर्वी एवं सिद्ध्यति। विद्या प्राप्तजन्मानं मनुष्यं मोक्षमार्गम् उपदिशति इति वाक्यं सिद्धं भवति। साधुत्वं कथम् इति चेत् उपदिशति द्विकर्मकः। क्रियापदं प्रयुक्तमस्ति उपदिशति इति, स च उपदिशति द्विकर्मकः। संस्कृते द्विकर्मकाः परिगणिताः केचन एव सन्ति, सर्वे न परिगणिताः। दुह्याच पचिदण्ड रुधिप्रच्छि चिब्रूषा सुजिमत्मुषाम् इति श्लोकेन द्विकर्मकाः धातवः परिगणिताः सन्ति। तेषु वदतिः नाम ब्रूञ् व्यक्तायां वाचि इति धातुः, वदतिः अपि अंतर्भूतः। श्लोके उक्ताः तदर्थकाः धातवः द्विकर्मकाः। श्लोके तु केचन धातवः उक्ताः, न केवलं ते धातवः, तदर्थकाः अन्ये धातवः अपि द्विकर्मकाः। मोक्षमार्गः एकं कर्म, मनुष्यः अपरं कर्म। अस्मिन् वाक्ये विद्या प्राप्तजन्मानं मनुष्यं मोक्षमार्गम् उपदिशति इति वाक्ये मोक्षमार्गः इति एकं कर्म, मनुष्यः अपरं कर्म। तस्मात् मनुष्यात् द्वितीया। प्राप्तजन्म इत्येतत् मनुष्यस्य विशेषणम् अस्ति, अतः विशेषणविशेष्ययोः समाना विभक्तिः अपेक्षिता। तस्मात् कारणात् तस्मात् अपि द्वितीया। अतः प्राप्तजन्मानं मनुष्यम् इति द्वितीयान्तः प्रयोगः शुद्धः। विद्या किं करोति इति चेत् प्राप्तजन्मानं
मनुष्यं मोक्षमार्गम् उपदिशति। एवं प्रयोगः उचितः। अत्र अद्यतनं पाठं समापयामि। सर्वेभ्यः नमः।